ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु ठञधिकारे कालाधिकारप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। तस्मिन् तृतीये पाठे सर्वादौ रात्र्यः संवत्सराच्च इति सूत्रस्थः विचारः अस्माभिः कृतः। तत्र विशेषस्तु समासान्तविधेः अनित्यत्वात् टच प्रत्ययः न भवति द्व्यहीन इत्यादिषु। अतः द्व्यहीनः इत्येव प्रयोगः भवति, अन्यथा द्व्यह्नीन इति अनिष्टः प्रयोगः भवति स्म। तच्च अनिष्टता प्रतिपादनपूर्वकम् इष्टता सिद्धिः च अस्माभिः तत्र गतपाठे विस्तरेण कृता। तदनन्तरं संख्यायाः संवत्सरसङ्ख्यस्य च इति सूत्रम् अस्माभिः पठितं। सप्तमाध्यायस्थमिदं सूत्रं। तत्र उक्तं यत् संख्यायाः उत्तरपदस्य वृद्धिः स्यात् ञदादौ इति। तत्र द्विसांवत्सरिकः इति प्रयोगः अस्माभिः साधितः। द्विषष्टिभृतः द्विषाष्टिकः। तदनन्तरं परिमाणान्तस्य इत्येव सिद्धे संवत्सरग्रहणं परिमाणग्रहणे कालपरिमाणस्य अग्रहणार्थं भवति इत्यपि तत्र सिद्धान्तः पठितः। तेन द्वैसमिक इति उत्तरपदवृद्धिर्न भवति इति च अस्माभिः तत्र दृष्टम्। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं वर्षाल्लुक्च। वर्षशब्दान्तात् द्विगोः नाम तादृशद्विगुः यः वर्षशब्दान्तः भवति तस्मात् तत्र वा विकल्पेन ख प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। तदनन्तरं तत्र पक्षे ठञ् वा लुक्च इति उक्तम्। अर्थात् आहत्य त्रीणि रूपाणि अत्र भवन्ति। द्विवर्षिणो व्याधिः, द्विवार्षिकः व्याधिः, द्विवर्षः व्याधिः इति च। तत्र द्विवार्षिकः इत्यत्र वृद्धिविषये कश्चन विशेषः तत्र अस्माभिः पठितः। तच्च सूत्रं वर्षस्या भविष्यति इति पठितं। तेन उक्तम् उत्तरपदस्य वृद्धिः स्यात् इति, अभविष्यति अर्थे गम्यमाने इति उक्तम्। द्विवार्षिकः इति रूपं गत उदाहरणे साधितं, तस्य सिद्धिः अत्र पुनः प्रदर्शिता। भविष्यति अर्थे तु यदि प्रत्ययः तर्हि तु द्वैवर्षिकः इत्येव प्रयोगः भवति इति पठितं। तत्र आदिवृद्धिरेव भवति, उत्तरपदादिवृद्धिस्तु न भवति इति च तत्र अस्माभिः दृष्टम्। तदनन्तरं तत्र मूले केचन सिद्धान्ताः पठिताः अस्य सूत्रस्य मूले। अधीष्टभृतयोः अभविष्यति इति प्रतिषेधः न। अधीष्टार्थे यः प्रत्ययः यश्च भृतार्थे प्रत्ययः विहितः तत्र अभविष्यति इति प्रत्ययः न भवति। कुतः? गम्यते हि तत्र भविष्यत्ता न तु तद्धितार्थः। तत्र भविष्यत्ता प्रकरणानुरोधेन गम्यते, परन्तु तद्धितार्थः भविष्यतः न वर्तते इति भावः। द्वे वर्षे अधिष्ठः भृतः वा कर्म करिष्यति इति द्विवार्षिकः मनुष्यः भवति इति तत्र उत्तरपदादिवृद्धिः निर्बाधा एव, एवं खलु इति अस्माभिः अत्र अस्मिन् सिद्धान्ते विस्तरेण चर्चा कृता। ततश्च परिमाणान्तस्य संज्ञाषाणयोः इति पूर्वं पठितमपि सूत्रक्रमानुरोधेन पुनः अत्र उपात्तं। तत्र उदाहृतं द्वौ कुडवौ प्रयोजनम् अस्य द्विकौडविकः प्रयोजनम् इति सूत्रमेव अग्रे पठिष्यते। तत्र तदस्य इत्यस्य अनुवर्तनं भवति, तस्य प्रयोजनम् इत्यस्मिन् अर्थे कौडविकः इति रूपं सिद्धं भवति। ततश्च द्वाभ्यां सुवर्णाभ्यां क्रीतं द्विसौवर्णिकं, द्वाभ्यां निष्काभ्यां क्रीतं द्विनैष्किकम् इति च रूपं तस्य अस्माभिः पुनः अत्र साधितं। यद्यपि पूर्वं तु अपेक्षानुरोधेन अन्यत्र
उत्तरपदादिवृद्ध्यर्थम् इदं सूत्रम् अस्माभिः स्वीकृतं पठितमासीत्। तत्र असंज्ञा कुतः इति चेत् पञ्चकपालाः परिमाणम् अस्य पाञ्चकपालिकम् इत्यादौ उत्तरपदवृद्धिः यथा न स्यात् इत्यादौ संज्ञायां गम्यमानायाम् उत्तरपदवृद्धिः यथा न स्यात् आदिपदवृद्धिरेव यथा स्यात् तदर्थं तत्र असंज्ञा इत्युक्तं। ततश्च तद्धितान्तः संज्ञा नाम तद्धितान्तः प्रयोगः यः सिद्धः भवति तस्य संज्ञात्वं गम्यते इति। ततः शाणपदे परतः उत्तरपदादिवृद्धेः निषेधः उक्तः द्वैषाणम् इति रूपं तत्र साधितम्। आदिवृद्धिरेव भवति इति भावः। ततश्च कुलिशब्दमपि केचित् पठन्ति इति तत्र वाक्यं दृश्यते। नाम अस्मिन् सूत्रे कुलिजशब्दस्यापि पाठं केचन कुर्वन्ति, अतः द्वै कुलिजिकः इत्यपि प्रयोगः भवति। नाम अत्रापि उत्तरपदादिवृद्धिर्न भवति, प्रथमपदादिवृद्धिरेव अत्र भवति इति भावः। समीचीनम् इति एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। अधुना तावत् तत्र वयम् अग्रिमं पाठम् एवम् अग्रिमस्य पाठस्य आरम्भं कुर्मः, अग्रिमं च सूत्रं पठामः। अग्रिमः तत्र पाठः अस्माकं तद्धितेषु ठञधिकारे कालाधिकारप्रकरणस्य चतुर्थः पाठः आरब्धः भवति। चतुर्थोऽयं पाठः अस्माभिः अधुना अग्रे पठनीयः वर्तते। तत्र अग्रे सूत्रम् अस्माभिः आरभ्यते। तच्च एवं भवति, चित्तवति नित्यम् इति। चित्तवति नित्यम् इत्यस्मिन् सूत्रे द्वे पदे भवतः। चित्तवति इति एकं पदं, सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। नित्यं, नित्यम् इति प्रथमान्तं पदं भवति। प्रकृतसूत्रं प्रति वर्षा लुक् इति अनुवर्तते। ततश्च तत्र अग्रे द्विगोर्वा इत्यस्मात् सूत्रात् द्विगोः इत्यनुवर्तते। तमाधिष्ठो भृतो भूतो भावि इति सूत्रम् अनुवर्तते। कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति इमाः च अनुवृत्तयः अत्र लभ्यन्ते। ततः अपि च तेन निर्वृत्तम् इत्यपि अर्थः अत्र सम्बध्यते। पञ्च अर्थाः तत्र अग्रे सङ्क्रान्ताः भविष्यन्ति इति पूर्वम् अस्माभिः उक्तमेव खलु, प्रतिपादितमेव अस्ति। अतः अस्तु, ततः तत्र चित्तवति इत्यस्य विग्रहः कथं कर्तव्यः चेत्, चित्तम् अस्मिन् अस्ति इति चित्तवान् तस्मिन् चित्तवति एवं रीत्या विग्रहः भवति कर्तव्यः। समीचीनम्। तत्र प्रत्ययस्येति मूले पश्यन्तु किमुक्तम्। वर्षशब्दान्तात् सूत्रार्थः, वर्षशब्दान्तात् द्विगोः प्रत्ययस्य नित्यं लुक् स्यात् चेतने प्रत्ययार्थे इति। एवं खलु, नाम प्रत्ययस्य अर्थः चेतनः यदि वर्तते तर्हि नित्यं लुक् भवति इति भावः। द्विवर्षोदारकः इत्युच्यते। समीचीनं। व्याख्याता तत्र कथयन्नस्ति, खस्य ठश्चेत्यर्थः। वर्षशब्दान्तात् द्विगोः प्रत्ययस्य नित्यं लुक् स्यात्। द्विगोः विहितः यः प्रत्ययः, द्विगुः च कीदृशः, वर्षशब्दान्तः। एवं खलु। कथयति दारकः बालकः, दारकः बालकः भवति। अतः तत्र तदेव द्विवर्षशब्दात् अथवा प्रकृते द्वौ वर्षौ भूतः इति, अथवा उक्तेषु अनुकूलेषु अर्थेषु तत्र पञ्चसु यस्य कस्यापि तत्र प्रसङ्गानुरोधेन अथवा सङ्गत्यनुरोधेन
प्रत्ययस्य विधानं कृत्वा, नाम ठञ् प्रत्ययः एव भवति, परन्तु तस्मिन् अर्थे प्रत्ययविधानं कृत्वा द्विवर्ष इति शब्दात् तत्र ठञ् यः वर्तते विहितः तस्य नित्यतया लुक् भवति, अतः द्विवर्ष इत्येव अवशिष्यते। दारकशब्दस्य तु अर्थः उक्तः एव, बालकः इति। इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। बालकः च चित्तवान् भवति इति च वयं जानीमः, सः चेतनः अस्ति। अतः अग्रिमं सूत्रम् अत्र वयं पठामः, तच्च वर्तते एवं। षष्टिकाः षष्टिरात्रेण पच्यन्ते इति। षष्टिकाः इति तत्र प्रथमविभक्तेः बहुवचनान्तं रूपं भवति। षष्टिरात्रेण तृतीयाविभक्तेः एकवचनान्तमिदं रूपं भवति। पच्यन्ते क्रियापदमिदं भवति, कर्मणि लटि प्रथमपुरुषस्य बहुवचनान्तमिदं क्रियापदं भवति। समीचीनम्। अत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ठञ् कालात् एते अधिकाराः अन्तर्भवन्ति। किं कथयति व्याख्याता? तृतीयान्तात् इति मूले पश्यन्तु। तत्र अग्रे ततः पूर्वमन्यदपि कश्चन उक्तः अस्ति विशेषः, बहुवचनम् अतन्त्रम्। षष्टिको धान्यविशेषः, नाम बहुवचनं यत्पर्युक्तं प्रकृते वर्तते, इदम् अतन्त्रम् अर्थात् गौणं वर्तते। नाम प्रकृते बहुवचनेन एव भाव्यमिति नास्ति आवश्यकम्। एकवचनमपि भवितुम् अर्हति, बहुवचनमपि भवितुम् अर्हति। एवं खलु? तर्हि तत्र कथयति षष्टिको धान्यविशेषः, नाम षष्टिकः इत्यपि भवितुम् अर्हति। षष्टिकः धान्यविशेषः वर्तते। तृतीयान्तात् कन् रात्रशब्दलोपश्च निपात्यते। प्रकृते नाम एतेन सूत्रेण षष्टिकाः इति शब्दः सिद्धशब्दः निपात्यमानः वर्तते। एवं खलु? किं कथयति? तृतीयान्तात् कन् रात्रशब्दलोपश्च निपात्यते। षष्टिरात्र इति शब्दः यः वर्तते खलु, षष्टिरात्रेण पच्यन्ते अथवा षष्टिरात्रेण पच्यते अथवा षष्टिरात्रेण पच्येते, एवं खलु? अतः षष्टिरात्र इति तृतीयान्तात् शब्दात् कन् प्रत्ययः अपि च रात्र इति शब्दस्य लोपः, तर्हि किम् अवशिष्यते? षष्टिक। तत्र यथावचनविवक्षं षष्टिकः षष्टिकौ षष्टिकाः इति एवं रीत्या रूपाणि अत्र अस्माभिः प्रयोक्तुं शक्यन्ते। समीचीनम्। प्रयोगानुरोधेन एव तत्र बहुवचनम् अतन्त्रं वर्तते इत्युक्तं वर्तते। भाष्येऽपि इदम् अतन्त्रत्वम् उक्तं स्याद् वा इति तु द्रष्टव्यं। तदर्थं भाष्यमेव द्रष्टव्यं। समीचीनं। तर्हि षष्टिकाः इति पदम् अत्र धान्यविशेषार्थे प्रयुक्तं। नाम षष्टिः रात्र्यः तत्र अपेक्षिताः वर्तन्ते, तदा तेषां क्षेत्रे परिपाकः जायते। अतएव षष्टिधान्यमिति प्रसिद्धं वर्तते खलु। अत एव तत्र तादृशतण्डुलानाम् अथवा तादृशव्रीहीणां षष्टिधान्यमिति नाम प्रसिद्धं भवति। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रम् एवं वर्तते, तेन परिजय्य लभ्यकार्यसुकरम् इति। तत्र तेन इति तृतीयान्तं पदं वर्तते, तृतीयाविभक्तेः एकवचनान्तं वर्तते। तद् इति मूलशब्दः तत्र भवति। परिजय्य लभ्यकार्यसुकरम्,
इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। परिजय्यञ्च लभ्यञ्च कार्यञ्च सुकरञ्च, परिजय्यलभ्यकार्यसुकरं समाहारद्वन्द्वसमासः अत्र भवति। ततः प्रकृते किं किम् अनुवर्तते तदपि द्रष्टव्यं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ठञ् कालात् एते च अत्र अनुवर्तन्ते। कः सूत्रार्थः? व्याख्याता सूत्रार्थं कथयन्नस्ति। मूले तु उदाहरणमेव प्रदत्तं, पश्यन्तु व्याख्यायां। तेन परिजय्यं, तेन लभ्यं, तेन कार्यं, तेन सुकरम् इत्यर्थेषु तृतीयान्तात् ठञ् इत्यर्थः। नाम एतेषु अर्थेषु तृतीयान्तात्, तृतीयान्तमिति कुतः लभ्यते? तत् प्रथमं पदं तेन इति वर्तते। अतः ठञ् प्रत्ययः भवति। तेन परिजय्यं, तेन लभ्यं, तेन कार्यं, तेन सुकरम् इति। सम्यक्। व्याख्याता अग्रे कथयति, परिजय्य इत्यस्य विवरणं जेतुं शक्य इति। परिजय्यः इत्यस्य विवरणं जेतुं शक्य। मूले उदाहरणं पश्यन्तु। मासेन परिजय्यः अर्थात् तस्य विवरणम् अग्रे कथितं। किं? जेतुं शक्यः नाम मासेन परिजेतुं शक्यः। मासिकः व्याधिः नाम मासाभ्यन्तरे अस्य निवारणं कर्तुं शक्यते औषधादिसेवनेन इति भावः। सम्यक्। अतः प्रकृते तत्र मासशब्दात् मासकालवाचकः शब्दः वर्तते। अतः तस्मात् प्रकृते तेन परिजय्यः इत्यस्मिन् अर्थे ठञ् सति मासिक इति रूपं सिद्धं भवति। अर्थभेदः वर्तते। एवं किल? ततश्च अग्रे नाम सर्वेषु अर्थेषु एकमेव उदाहरणं दत्तमेतेन। किं? मासेन परिजय्यः मासिकः, मासेन लभ्यं मासिकं, मासेन परिजय्यं तेन लभ्यं तेन कार्यं, मासेन लभ्यं मासिकं, मासेन कार्यं मासिकं, मासेन कर्तव्यम् इत्यर्थः मासिकं, मासेन सुकरं नाम एकेन मासेन सुकरं सरलं भवति इत्यपि अर्थेन। नाम सर्वेषु अपि सर्वान् अर्थान् आदाय एकेन एव वाक्येन सर्वाणि उदाहरणानि उक्तवान् व्याख्याता। यथा मुख्यम् उदाहरणं तु सर्वत्र मासिकम् इत्येव वर्तते। अस्य स्थाने सप्ताहशब्दोऽपि स्वीकर्तुं शक्यः, कालवाचकत्वं तस्य शब्दस्य अपेक्षितं तावदेव। एवं खलु? मासेन परिजय्यः जेतुं शक्यः, मासिकः व्याधिः, मासेन लभ्यं कार्यं सुकरं वा मासिकम्। व्याख्याता किं कथयति? तावदेव, एतावदेव। एतावानेव विशेषः तेन परिजय्य लभ्यकार्यसुकरमिति सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं। तदस्य ब्रह्मचर्यम् इति। तत्र तद् इति द्वितीयान्तं, द्वितीयाविभक्तेः एकवचनान्तं पदं भवति। अस्य इति षष्ठ्यन्तम्, इदम् इत्यस्य शब्दस्य षष्ठीविभक्तेः एकवचनान्तम् अस्य इति पदं भवति। सम्यक्। ब्रह्मचर्यम् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं ब्रह्मचर्यम् इति भवति। प्रकृतसूत्रं प्रति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ठञ् कालात् एतावत्यः अनुवृत्तयः समायान्ति। समीचीनं। तत्र सूत्रार्थः वक्ष्यते, ततः पूर्वं व्याख्यात्रा काचित् स्पष्टता क्रियमाणा वर्तते। ननु द्वितीयान्तात् इति कथम्? एवं खलु? द्वितीयान्तात् कालवाचिनः इत्यादि सूत्रार्थः वक्ष्यते।
उक्तः सूत्रार्थमेव आदौ पश्यामः। द्वितीयान्तात् कालवाचिनः अस्य इत्यर्थे प्रत्ययः स्यात्, तदस्य ब्रह्मचर्यम् इत्यस्मिन् अर्थे प्रत्ययः स्यात् इति भावः। अस्य केवलम् अस्य इत्यस्मिन्नेव अर्थेन, परन्तु तदस्य ब्रह्मचर्यं, तत् औत्सर्गिकठञ् प्रत्ययः भविष्यति, तत् अस्य इत्यस्मिन् अर्थे, परन्तु ब्रह्मचर्यार्थे गम्यमाने इति भावः। ब्रह्मचर्यार्थः तत्र गम्यमानः स्यात् इत्यपि अपेक्षा तत्र काचिद् वर्तते। समीचीनम्। कथयति सूत्रे ब्रह्मचर्यविशेषणस्य तच्छब्दस्य प्रथमान्तत्वादिति इत्यतः आहा इति। नाम सूत्रे ब्रह्मचर्यविशेषणस्य, ब्रह्मचर्यस्य विशेषणत्वेन तच्छब्दः यः प्रयुक्तः तद् इति प्रथमान्तत्वात्, तस्य प्रथमान्तत्वम् अस्ति, एवं खलु। इत्यतः आह अत्यन्तेति, एवं खलु। मूले पश्यन्तु, अत्यन्तसंयोगे द्वितीया, नाम कालाध्वनोरत्यन्तसंयोगे इति पठितं खलु अस्माभिः। कथयति तथा च कालविशेषाभिव्याप्तं ब्रह्मचर्यम् अस्य इत्यर्थे कालात् प्रत्ययः, नाम कालविशेषाभिव्याप्तं, सः कालः मासात्मको वा सप्ताहात्मको वा वर्षात्मको वा, तदभिव्याप्तं ब्रह्मचर्यम् अस्य इत्यस्मिन् अर्थे कालात् कालवाचकात् प्रत्ययः भवति इति भावः। इदं प्रति ब्रह्मचर्यं विशेषणम्, इदम् अर्थात् अस्य इत्यत्र इदं शब्दः यः प्रयुक्तः तत् प्रति ब्रह्मचर्यं विशेषणं भवति इति कथयति। सम्यक्। मासिकः ब्रह्मचारी इति उदाह्रियते, तत्र पश्यन्तु। मासं ब्रह्मचर्यम् अस्य स मासिकः ब्रह्मचारी, नाम पूर्वं तच्छब्देन प्रथमान्तत्वं तच्छब्दस्य वर्तते इति आशङ्क्यते, परन्तु तत्र द्वितीयान्तता एव स्वीक्रियते, एवं खलु। अतः मासं ब्रह्मचर्यम् अस्य सः मासिकः ब्रह्मचारी इति खलु उच्यते। तर्हि तत्र मास इति शब्दात् ठञ् औत्सर्गिकः ठञ् प्रत्ययः भवति, तदस्य ब्रह्मचर्यम् इत्यस्मिन् अर्थे। अतः अयं ब्रह्मचारी मासिकः ब्रह्मचारी वर्तते, मासं यावत् सम्यक्तया ब्रह्मचर्यं पालयति, परिपालयति इति भावः। कथयति अग्रे, मासाभिव्याप्तब्रह्मचर्यवान् इत्यर्थः। मासाभिव्याप्तं यद् ब्रह्मचर्यं तद्वान्, तद्युक्तः यः, सः अयं ब्रह्मचारी भवति। समीचीनम्। ततः अग्रे अर्धमासिक इति उदाहरणान्तरं दत्तं, नैव आर्धमासिक इति। कथयति अर्धात् परिमाणस्य इति उभयपदवृद्धिः, अर्धात् परिमाणस्य इति पूर्वं पठितं खलु, तेन उभयपदवृद्धिः भवति अत्र ठञ् परतः, एवं खलु। अर्धमासं ब्रह्मचर्यम् अस्य सः आर्धमासिको ब्रह्मचारी इति भावः इति उदाहरणस्य समग्रः अर्थः। सम्यक्। अग्रे कथयति अत्र इदं शब्दार्थस्य ब्रह्मचारिणः प्राधान्यम् इति। इदं शब्दार्थः यः कः ब्रह्मचारी यः वर्तते तस्य प्राधान्यं वर्तते। कथयति मासाभिव्याप्तं ब्रह्मचर्यं तु तद्विशेषणमिति स्थितिः। मासाभिव्याप्तं ब्रह्मचर्यं यद् वर्तते तत्तु तस्य विशेषणं भवति इदं शब्दस्य, एवं खलु। परन्तु इदं शब्दार्थः यः वर्तते सः तु ब्रह्मचारी, तस्य च ब्रह्मचारिणः अत्र प्राधान्यं भवति इति भावः। मासाभिव्याप्तं ब्रह्मचर्यं तु तद्विशेषणं, तस्य नाम तस्य कस्य, ब्रह्मचारिणः वा अथवा इदं शब्दस्य अर्थस्य, इदं शब्दस्य वा, अत्र इदं शब्दार्थस्य ब्रह्मचारिणः प्राधान्यम् इत्युक्तं। मासाभिव्याप्तं ब्रह्मचर्यं तु तद्विशेषणम् इति स्थितिः इति। इदं शब्दस्य इत्येव अर्थः। अग्रे कथयति यद्वेति, मूले पश्यन्तु, यद्वा प्रथमान्तात्
अस्ति इत्यर्थे प्रत्ययः, प्रथमान्तात् अस्य इत्यर्थे प्रत्ययः। इदानीं प्रकारान्तरेणापि तत्र प्रथमान्तता अपि स्वीक्रियमाणा वर्तते तद् इत्यस्य, एतावता तु द्वितीयान्तता गृहीता, इदानीं प्रथमान्तता अपि स्वीक्रियमाणा वर्तते। तत्र कथयन्नस्ति यद्वा प्रथमान्तात् अस्य इत्यर्थे प्रत्ययः, सूत्रे तदिति प्रथमान्तं, सूत्रे तदिति प्रथमान्तमेव। ब्रह्मचर्यमिति षष्ठ्यर्थे प्रथमा, ब्रह्मचर्यमित्यत्र षष्ठ्यर्थे प्रथमा स्वीक्रियताम्। तद् अस्य ब्रह्मचर्यस्य षष्ठ्यर्थे प्रथमा तत्र वर्तते इति। तथा च प्रथमान्तात् कालवाचिनः अस्य ब्रह्मचर्यस्य इत्यर्थे ठञ् इति फलति। तथा रीत्या व्याख्याने सति एवं रीत्या सूत्रस्य अर्थः फलति। तदाह प्रथमान्तादिति मूले उक्तं खलु। प्रथमान्तात् अस्य इत्यर्थे प्रत्ययः, कालवाचिनः इति शेषः, नाम प्रथमान्तात् कालवाचिनः अस्य इत्यस्मिन् अर्थे प्रत्ययो भवति इति भावः। अस्य इत्यर्थे इति अस्य ब्रह्मचर्यस्य इत्यर्थः इत्यर्थः अस्य ब्रह्मचर्यस्य इत्यर्थे इत्यर्थः, ब्रह्मचर्यस्य इति अर्थे भवति इति। अस्य नाम कस्य, ब्रह्मचर्यस्य इति अर्थः तत्र परिवर्तितः भवति इति भावः। एवं खलु। उदाह्रियते। ततः पूर्वं किमपि अन्यदपि कथयन्नस्ति। मासः अस्य इत्यनन्तरं ब्रह्मचर्यस्य इति शेषः अस्तु, नाम मूले उदाहरणं यद्दत्तं, मासः अस्य इति मासिकं ब्रह्मचर्यं, मासः अस्य एतदनन्तरं ब्रह्मचर्यस्य, नाम मासः अस्य ब्रह्मचर्यस्य इति मासिकं ब्रह्मचर्यम्, एवं खलु इति शेषः कथयति। अस्मिन् पक्षे ब्रह्मचर्यमेव प्रत्यार्थत्वात् प्राधान्यम्। एवं रीत्या यदि प्रथमान्तता स्वीक्रियते तदित्यस्य, तर्हि तु ब्रह्मचर्यमेव तत्र प्रत्ययार्थत्वं भजते, अतः तस्यैव प्रत्ययार्थत्वात् तद् ब्रह्मचर्यमेव प्रत्ययार्थत्वात् प्राधान्यं भजते इति भावः। एवं खलु। इदमर्थस्तु शेषः नैव, इदमर्थस्तु तद्विशेषणम् इति बोध्यम्, इदमर्थस्तु तस्य ब्रह्मचर्यस्य विशेषणं भवति इति भावः। समीचीनम् इति कश्चन तत्र चिन्तनस्य, नाम सूत्रार्थस्य प्रकारद्वयेन अत्र विचारः विहितः। अग्रे उपसङ्ख्यानमिति तत्र वार्तिकमेकम् अस्ति मूले पठ्यमानं, तत्र पश्यन्तु। महानाम्नादिभ्यः षष्ठ्यन्तेभ्य उपसङ्ख्यानम् इति, एवं खलु। तत्र महानाम्न्यादिभ्यः, नाम महानाम्न्यादयः केचन शब्दाः वर्तन्ते, तेभ्यः षष्ठ्यन्तेभ्यः, ते कीदृशाः अपेक्षिताः, षष्ठ्यन्ताः अपेक्षिताः, तेभ्यः षष्ठ्यन्तेभ्यः उपसङ्ख्यानं, कस्य उपसङ्ख्यानं, ठञ् उपसङ्ख्यानम् अस्तु। व्याख्याता कथयति अस्य ब्रह्मचर्यम् इत्यर्थे ठञ् इति शेषः एव, तत्र अस्य ब्रह्मचर्यम् इत्यस्मिन् अर्थे ठञः उपसङ्ख्यानं कर्तव्यम् इति भावः। समीचीनम्। उदाह्रियते महानाम्निक इति, तत्र मूले उदाहरणं प्रदत्तं वर्तते खलु, ततः पूर्वं मूले किमपि अन्यदपि उच्यमानमस्ति। किं, महानाम्न्यो नाम विदामघवन् इत्याद्याः ऋचः। ओहो, तथा नाम ऋग्वेदे विदामघवन् इत्यादयः काश्चन ऋचः वर्तन्ते, तासां नाम महानाम्न्यः इति उच्यते। महानाम्नि, महानाम्न्यौ, महानाम्न्यः इति, ताः महानाम्न्यः भवन्ति इति। तासाम् अर्थात् तासां ऋचां ब्रह्मचर्यम् अस्य इति महानाम्निकः इति कथयति। अग्रे व्याख्यातारं पश्यन्तु। महानाम्नि शब्दस्य
ऋग्विशेषेषु रूढस्य नित्यस्त्रीलिङ्गत्वात् भाषितपुंसकत्वाभावात् भस्याढे तद्धिते इति पुंवत्पन्नेति भावः। नाम महानाम्नी इत्यस्मात् शब्दात् परतः ठञ् प्रत्यये परतः भस्याढे तद्धिते इति तेन पुंवत्वं न भवति, पुंवद्भावो न भवति इत्यर्थः। सम्यक्। अतः तत्र महानाम्नि ठञ्, ठञः इकः, इकादेशः, महानाम्नि इक, इलोपः, महानाम्न इक, महानाम्निक, सुप्रत्ययः सस्य ऋत्वे विसर्गति, महानाम्निकः इति सिद्ध्यति। अन्यथा महानामिकः इति अनिष्टं रूपं भवति स्म। समीचीनम्। तर्हि तत्र महानाम्नि इत्यत्र प्रयोगस्तु माहानाम्निकः इति। एवमेव सत्यम्। अत्र आदिवृद्धिः अपि साधनीया भोः। आदिवृद्धिरपि वक्तव्या। केन? तद्धिते शोचामादेः। अत एव माहानाम्निकः इति खलु प्रयोगः सिद्धः भवति। अग्रे किं कथयति? हरदत्तस्त्विति मूले पश्यामः। हरदत्तस्तु भस्याढेति पुंवद्भावान् माहानामिकति इत्याह। एवमेव हरदत्ताचार्यस्तु पुंवद्भावं करोति। काशिकायाः पदमञ्जरी इत्याख्यायाः व्याख्यायाः प्रणेता महान् वैयाकरणः प्राचीनः। एवं खलु? कथयति? महानाम्निकम् इत्येव भाष्ये उदाहृतत्वात् इदम् उपेक्ष्यमिति भावः। नाम प्रकृते हरदत्तस्तु इति तस्य पक्षः अत्र प्रदत्तः, सः तु पक्षः न स्वीक्रियते। महाभाष्ये तु महानाम्निक इत्येव प्रयुक्तम्। अतः महाभाष्यस्य सङ्गतं यदस्ति तदादौ प्रतिपाद्य हरदत्तस्यापि मतं प्रदत्तं, परन्तु तदिदम् उपेक्ष्यं, यतः भाष्यविरुद्धम्। अतः भाष्यविरुद्धम् अस्ति वा न वा इति इतोपि सूक्ष्मतया ज्ञानाय तु अस्माभिः स्वयमेव भाष्यमपि द्रष्टव्यं। न यद्यपि एतैः विद्वद्भिः सम्यगेव उच्यते, तथापि आत्मसन्तुष्ट्यर्थं सकृत् इतोपि महाभाष्यं द्रष्टुं शक्यते। समीचीनम्। ततः अग्रे वार्तिकम् इतोपि एकं दृश्यते। चतुर्मासान्नो यज्ञे तत्र भवेत्यर्थे। चतुर्मासात् पञ्चम्यन्तं पदं भवति। ण्यः इति सप्तम प्रथमान्तमे, ण्यः इति प्रथमान्तं भवति विधीयमानं। यज्ञे इति सप्तम्यन्तं, तत्र इति अव्ययं, भवः इति प्रथमान्तम्, इति अव्ययम्, अर्थे इति सप्तम्यन्तम् इति वार्तिकस्य पदच्छेदः। कोऽर्थः? तत्र कथयति मूले व्याख्याता कथयति वार्तिकमिदं नाम इदं वार्तिकम् अस्ति, अस्तु। किं कथयति? तत्र भवः यज्ञः इत्यर्थे। कोऽर्थः? तत्र भवः यज्ञः इति अर्थः वर्तते इत्यर्थे। चतुर्मासशब्दात् सप्तम्यन्तात् ण्यः वाच्यः इत्यर्थः। चतुर्मासशब्दात् तत्रापि कीदृशान्तात्? सप्तम्यन्तात् ण्यप्रत्ययः वक्तव्यः इति तस्य अर्थः। सम्यक्। इति वार्तिकस्य अर्थः एवं भवति। उदाह्रियते। चतुर्ष्विति मूले पश्यन्तु। चतुर्षु मासेषु भवन्ति चातुर्मास्यानि यज्ञकर्माणि इति। एवं किल? अतः अत्र चतुर्मास इत्यस्मात् शब्दात् ठञ् प्रत्ययः, ण्यप्रत्ययः। चतुर्मास ण्य, आदिवृद्धिः। चातुर्मास य, सकारोत्तरवर्तिनः अकारस्य यस्य चैतन्येन लोपः। चातुर्मास्य, चातुर्मास्य। एवं खलु? बहुवचने चातुर्मास्यानि, फलं फले फलानि इति वदति। चातुर्मास्यानि कुतः? यज्ञकर्माणि इति विशेष्यपदं नपुंसकलिङ्गे वर्तते। अतः चातुर्मास्यानि मानि यज्ञकर्माणि। सम्यक्। व्याख्याता कथयति चतुर्षु मासेषु अतीतेषु, एवमेव चतुर्षु मासेषु अतीतेष्वित्यर्थः इति। एवं खलु? यानि यज्ञकर्माणि जायन्ते अथवा भवन्ति तानि चातुर्मास्यानि इति उच्यन्ते, इति उच्यते इति भावः। सम्यक्। इति
एतावान् विशेषः अस्मिन् वार्तिके भवति। अग्रे पुनः वार्तिकमस्ति। कथयति अणसंज्ञायाम् इत्यस्ति वार्तिकं। सम्यक्। तत्र अण इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। संज्ञायाम् इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। ततः तत्र कथयति व्याख्यातः इदमपि वार्तिकमेव वर्तते। चतुर्मासशब्दात् भवार्थे अणवाच्यः संज्ञायामित्यर्थः। चतुर्मासशब्दात् भवार्थे कः भेदः तर्हि? पूर्वं यदुक्तम् अत्र च यदुक्तं प्रत्यययोः भेदः अस्ति। प्रत्यययोः भेदः अस्ति एवं खलु? पूर्वं किमुक्तं? तत्र भवः यज्ञः इत्यस्मिन् अर्थे चतुर्मासशब्दात् सप्तम्यन्तात् ण्यप्रत्ययः वक्तव्यः। अधुना किमुच्यमानं वर्तते? चतुर्मासशब्दात् भवार्थे, अत्र केवलं भवार्थे एव अणप्रत्ययः संज्ञायां गम्यमानायाम् इत्युच्यते। एवं खलु? उदाहरणं पश्यामः। चतुर्ष्विति मूले पश्यन्तु। चतुर्षु मासेषु भवति चातुर्मासी आषाढी पौर्णमासी इति। व्याख्यातारं पश्यन्तु। फाल्गुनीं पौर्णमासीम् आरभ्य चतुर्षु मासेषु अतीतेषु इत्यर्थः। एवम् उदाहरणस्य अर्थं बोधयन्नस्ति। कथयति आषाढीति। एवं खलु? चतुर्षु मासेषु भवति चातुर्मासी आषाढी पौर्णमासी, नाम एषा आषाढी पौर्णमासी चातुर्मासी वर्तते इति भावः। सम्यक्। कथयति आषाढ्याः पौर्णमास्याः चतुर्मासीति संज्ञा। एवं खलु? नाम या पौर्णमासी आषाढी वर्तते तस्याः चातुर्मासी इति नाम वर्तते। नाम 4 मासाः अतीताः, तदनन्तरम् एषा पौर्णमासी या वर्तते सा चातुर्मासी पौर्णमासी वर्तते इति संज्ञा इति भावः। सम्यक्। कथयति तर्हि प्रकृते किं? चतुर्मास इत्यस्मात् शब्दात् अणप्रत्ययः। आदिवृद्धौ चातुर्मास इति शब्दः सिद्धः भवति। अण्णन्तत्वात् टिड्ढाणयद्वस्य दघ्नय इत्यादिना सूत्रेण ञि भवति स्त्रीत्वविवक्षायां चातुर्मास इ अलोपः चातुर्मास इ चातुर्मासी इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे व्याख्यात्रा किमपि अन्यदपि उच्यमानं वर्तते। आम्, मूले तदुक्तं खलु अण्णन्तत्वात् ङि, तदस्माभिः उक्तमेव। अग्रे कथयति न च तत्र भवः इति अणा एव सिद्धम् इति वाच्यं। नाम तत्र भवः इत्यनेन यः अणप्रत्ययः विधीयते तेन अणा एव चातुर्मासी इति रूपं सिद्धं भवति इति न वक्तव्यं। कुतः? द्विगोर्लुग्नपत्ये इति लुङ् निवृत्त्यर्थत्वात्। नाम द्विगोर्लुग्नपत्ये इत्यनेन सूत्रेण तस्य अणः लुग् भवति स्म अन्यथा। तस्य अत्र लुगः प्रवृत्तिः न भवतु, तस्य लुगः निवृत्तिः अत्र भवतु। एतदर्थम् अणसंज्ञायाम् इति वार्तिकं तत्र आरभ्यते, तत्र पठ्यते इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। समीचीनम्। ततः प्रकृते तत्र अग्रे अग्रिमं सूत्रम् अत्र आरभ्यते। तच्च वर्तते एवं। तस्य च दक्षिणा यज्ञाख्येभ्यः इति वर्तते अग्रिमं सूत्रम्। तत्र तस्य इति एकं पदं वर्तते, षष्ठ्यन्तं हि तत्पदं भवति। च इति अव्ययपदं भवति। दक्षिणा इति तत्र सप्तम्यन्तं पदं भवति। यज्ञाख्येभ्यः, क्षन्तव्यं, दक्षिणा इति प्रथमान्तं पदं भवति। यज्ञाख्येभ्यः इति पञ्चम्यन्तं पदं भवति। एवं खलु? तत्र यज्ञम् आचक्षते इति यज्ञाख्याः, तेभ्यः यज्ञाख्येभ्यः इति विग्रहः तत्र ज्ञेयः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ठञ् कालात् एतच्च सर्वमत्र अनुवर्तते। सूत्रार्थः उच्यते। तस्य
दक्षिणा इत्यर्थे कः अर्थः तस्य च दक्षिण तस्य च दक्षिणा नाम दक्षिणा तस्य दक्षिणा इति अर्थः वर्तते कथयति यज्ञकालवृत्तिभ्यः नाम यज्ञकालवृत्तिवाचकाः ये शब्दाः वर्तन्ते यज्ञकालवाचकाः ये शब्दाः वर्तन्ते तेभ्यः ठञ् प्रत्ययः स्यादित्यर्थः इति अर्थो भवति सम्यक् अग्रे उच्यते तत्र द्वादशाहस्य इति उदाहरणमुच्यते पश्यन्तु द्वादशाहस्य दक्षिणा द्वादशाहिकी इति तर्हि तदेव द्वादशाः इत्यस्मात् शब्दात् प्रकृते ठञ् प्रत्ययः भवति इकादेशः भवति आदिवृद्धिः भवति ठञ्यन्तत्वात् ङि भवति द्वादशाहिक द्वादशाहिकी सुप्रत्ययः अन्यादिनासोर्लोपे सति द्वादशाहिकी इति रूपं सिद्धं भवति इति भावः सम्यक् अग्रे कथयति द्वादशदिनसाध्यसुत्याकः क्रतुर्द्वादशाः इति नाम द्वादशदिनसाध्यः यः सुत्याकः नाम यज्ञविशेषः यः वर्तते सः क्रतुर्द्वादशाः नाम तादृशः क्रतुः यज्ञः द्वादशाः वर्तते एवं खलु तस्य इत्यर्थः नाम तादृशस्य द्वादशाहस्य यज्ञस्य दक्षिणा या वर्तते सा द्वादशाहिकी दक्षिणा इत्युच्यते सम्यक् ततः कथयति कालोपसर्जनक्रतुवाचित्वात् अयमपि कालवृत्तिरिति भावः नाम कालोपसर्जनक्रतुवाचित्वात् अयमपि कालवृत्तिरिति भावः नाम द्वादशाः इति शब्दः यः वर्तते सः शब्दः यः क्रतोः विशेषणं वर्तते सः कालवाचकः शब्दः भवति इति भावः कुतः यथा 12 दिनानि यावत् सः यज्ञः प्रचलति खलु कालोपसर्जनक्रतुवाचित्वात् नाम कालार्थस्य तत्र उपसर्जनत्वं भवति एवं खलु इदानीम् उपसर्जनशब्देन अत्र गौणत्वं विवक्षितं वा इति चिन्तनीयम् एवं खलु क्रतुवाचित्वात् नाम तस्य यज्ञवाचकत्वं वर्तते अयमपि कालवृत्तिरिति नाम अयं द्वादशाः शब्दोऽपि कालवृत्तिरेव भवति अतः कालात् इत्यनेन इत्यस्यापि अत्र अनुवर्तनं भवति ठञ् प्रत्ययः अत्र भवति अर्थस्तु अत्र उच्यते तस्य दक्षिणा यज्ञवाचकः अयं शब्दः वर्तते यज्ञाख्यात्वम् अस्य गम्यमानं वर्तते इति भावः कथयति कालात् इत्यधिकारसूत्रैः यथा कथञ्चित् कालबोधकस्य ग्रहणम् इति तदस्य परिमाणमिति सूत्रे भाष्ये स्पष्टम् एतद् अधिकारसूत्रं यद् वर्तते कालात् यथा कथञ्चित् कालबोधकस्य ग्रहणं नाम कालबोधकस्य शब्दस्य एव ग्रहणं कर्तव्यं वर्तते अस्मिन् अधिकारे इति तदस्य परिमाणम् इत्यत्र भाष्ये उक्तं वर्तते अतः द्वादशाः इति शब्दः प्रकृते यद्यपि यज्ञस्य विशेषणं भूतः स्यात् परन्तु कालविशेषवाचकत्वमपि तस्य अत्र ग्राह्यमेव इति भावः एवं खलु अग्रे कथयति नन्वेवं सति अग्निष्टोमस्य दक्षिणा अग्निष्टोमः यज्ञविशेषः आग्निष्टोमिकी इत्यत्र ठञ् न स्यात् अत्र ठञ् प्रत्ययः न स्यात् कुतः अग्निष्टोमशब्दस्य कथञ्चिदपि कालवाचित्वाभावादित्यत आह नाम अग्निष्टोमशब्दः यः वर्तते सः कालवाचकस्तु नास्ति खलु अतः तस्मात् कथं ठञ् प्रत्ययः तस्य च दक्षिणा इत्यस्मिन् अर्थे इति चेत् तत्र कथयति आख्याग्रहणादकालादपि मूले उच्यते आख्याग्रहणात् अकालादपि नाम सूत्रे आख्याग्रहणं कृतं का वा अपेक्षा आख्याग्रहणस्य तस्य च दक्षिणा यज्ञेभ्यः इत्येव उच्यताम् आख्याग्रहणस्य अपेक्षा का तर्हि आख्याग्रहणसामर्थ्यात् अकालवाचकाः अग्निष्टोमादयः ये शब्दाः वर्तन्ते तेभ्योऽपि तस्य च दक्षिणा इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति इति भावः कथयति अन्यथा यज्ञेभ्यः इत्येव सिद्धे आख्याग्रहणवैयर्थ्यादिति भावः एवं खलु यज्ञेभ्यः इत्यनेनैव सिद्धः अपेक्षितः सिद्धार्थः लभ्यते खलु अतः आख्याग्रहणस्य वैयर्थ्यं स्यात् परन्तु आख्याग्रहणं व्यर्थं सज्ञापयति यत् तत्र अकालवाचकात् शब्दादपि तस्य दक्षिणा इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति सम्यक् तर्हि तत्र किम् उदाहृतं
आग्निष्टोमिकी इत्युदाहृतं खलु। अग्निष्टोमस्य दक्षिणा आग्निष्टोमिकी, नाम अग्निष्टोम इत्याख्यस्य यज्ञस्य दक्षिणा आग्निष्टोमिकी। अग्निष्टोम इति शब्दात् ठञ् सति तदेव आदिवृद्ध्यादिकं विधाय स्त्रियां ङीपि सति आग्निष्टोमिकी इति रूपं सिद्धं भवति। एवं वाजपेयस्य यागस्य, वाजपेय इति यागं, वाजपेयस्य यागस्य दक्षिणा वाजपेयिकी इति तत्र उदाह्रियते। समीचीनम्। अग्रे कथयति, व्याख्याता किमपि कथयन्नस्ति। वस्तुतस्तु यज्ञेभ्यः इत्येव उक्तौ कालात् इत्यधिकारात् द्वादशाहादिशब्देभ्यः एव स्यात्, न तु अग्निष्टोमादिशब्देभ्यः। आख्याग्रहणे तु अग्निष्टोमादिभ्यः द्वादशाहादिशब्देभ्यः सर्वेभ्यः यज्ञवाचिभ्यः इति भाष्ये स्पष्टम्। नाम आख्याग्रहणसामर्थ्यात् तत्र भिन्नमेव आख्याग्रहणस्य प्रयोजनं प्रतिपादितं वर्तते भाष्ये। किम् उच्यते? अग्निष्टोमादिभ्यः द्वादशाहादिशब्देभ्यश्च आख्याग्रहणे तु अग्निष्टोमादिभ्यः द्वादशाहादिशब्देभ्यश्च सर्वेभ्यः यज्ञवाचिभ्यः इति भाष्ये स्पष्टं। तर्हि भाष्ये यत् स्पष्टं तदेव खलु दीक्षितेनापि उच्यमानं वर्तते। पूर्वं किम् उक्तवान्? वस्तुतस्तु यज्ञेभ्यः इत्येव उक्तौ कालात् इत्यधिकारात् द्वादशाहादिशब्देभ्यः एव एवमेव सत्यं सत्यं। दीक्षितविरोधो नास्ति, दीक्षितेन यत् कथितं तदेव भाष्यस्य सिद्धान्ते एव दीक्षितेनापि उक्तः वर्तते। अतः भाष्ये अयं विषयः स्पष्टीकृत्य, भाष्ये अयं विषयः स्पष्टतया उक्तः वर्तते इति व्याख्यात्रा उच्यमानं वर्तते, तावदेव। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रम्, अन्तिमं च अस्य प्रकरणस्य सूत्रं प्रविशन्तः स्मः। तच्च एवम्। तत्र च दीयते कार्यं भववत् इति। तत्र इति अव्ययं भवति, च इत्यपि अव्ययं भवति। दीयते इति दाधातोः कर्मणि लटि प्रथमपुरुषस्य एकवचनं भवति। कार्यम् इति प्रथमान्तं भवति नपुंसकलिङ्गे। भववत् इति अव्ययं भवति। भव इव भववत्। सम्यक्। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ठञ् कालात् एते अधिकाराः लभ्यन्ते। समीचीनं। किं कथयति व्याख्याता तत् पश्यामः। सूत्रार्थं कथयन्नस्ति। कथयति तत्र दीयते तत्र कार्यम् इत्यर्थयोः अर्थद्वयम्। तत्र च दीयते कार्यम्, एवं किल? आम्। तत्र दीयते तत्र कार्यम्, एकः अर्थः कः? तत्र दीयते। अपरः अर्थः कः? तत्र कार्यम् इत्यर्थयोः, नाम इत्यनयोः द्वयोः अर्थयोः। सप्तम्यन्तात् कालवाचिनः, सप्तम्यन्तात् इति अर्थः कुतः लब्धः? यतः तत्र इति तत्र त्रल् प्रत्ययः सप्तम्यर्थे विहितः भवति, अतः तत्र इति अव्यये उच्यते। अग्रे सप्तम्यन्तात् कालवाचिनः भववत् प्रत्ययाः स्युरित्यर्थः। भववत् नाम तत्र भवः इति वत् प्रत्ययाः भवेयुः इत्येव विवक्षितं स्यात् उदाहरणेषु ज्ञास्यते। प्रावृषेण्यं, सत्यं सत्यं, तत्र भव इत्यस्मिन् अर्थे तद्वत् अत्र प्रत्ययाः भवेयुः इति भावः। तर्हि ठञ् न भविष्यति, भगवत् प्रत्ययः भविष्यति इति भावः। समीचीनं। मूले पश्यन्तु। प्रावृषि दीयते कार्यं वा प्राविषेण्यं, शरदि दीयते अथवा शरदि कार्यं वा शारदं। प्रावृषि दीयते प्रावृषेण्यं, प्रावृषि यत् कार्यं तदपि प्रावृषेण्यं। शरदि यद्दीयते तद् शारदं, शरदि यत् कार्यं तदपि शारदम् इति भावः उदाहरणयोः। समीचीनं। व्याख्याता कथयति प्रावृषेण्यः इति भवार्थे विहितम् इहा भवति इति भववत् इत्युक्तं खलु। तर्हि तत्र भव इत्यत्र अस्माभिः पठितं किं? प्रावृषेण्यः। अथ प्रावृष इति षकारान्तात् शब्दात् एण्य इति प्रत्ययः अत्र भवति। प्रावृषेण्य सुप्रत्ययः सस्य ऋत्विसर्गे सु इत्यस्य स्थाने अं पूर्वरूपं च विधाय प्रावृषेण्यम् इति रूपं सिद्धं भवति। शारदं तस्य अग्रे कथयति। शरदि दीयते कार्यं वा इत्यर्थः। शरदि यत् कार्यं दीयते तदपि तत्र
कथयति सन्धिवेलाद्युनक्षत्रेभ्योऽण् इति तत्र भवार्थे अण् प्रत्ययः खलु पठितः कथयति सन्धिवेलाद्यण् भवे विहितः इहापि भवति नाम तत्र यः अण् विहितः सः अत्रापि भवति अतः शारदम् इति रूपं सिद्धं भवति सम्यक् इदं वृत्त्यनुरोधेन नाम वृत्तिग्रन्थानुरोधेन इदं शारदम् इत्यस्य विषये वस्तुतस्तु अग्रे विशेषं कथयति वस्तुतस्तु तत्र कार्यं दीयते इत्यर्थे यज्ञाख्येभ्यः भवप्रत्ययाः स्युः इत्यर्थः वस्तुतः सूत्रस्य अर्थः एवं वर्तते इति कथयति एषः किं नाम काशिकायां सूत्रस्य अर्थः यः उक्तः सः तु प्रतिपादितः एवं खलु इदानीं कथयन्नस्ति वस्तुतस्तु तत्र कार्यं दीयते इत्यर्थे यज्ञाख्येभ्यः नाम यज्ञवाचकाः ये शब्दाः सन्ति तेभ्यः भववत्प्रत्ययाः स्युरित्यर्थः अग्निष्टोमे दीयते भक्तम् आग्निष्टोमिकं कार्यग्रहणाद् अग्निष्टोमे दीयते हिरण्यम् इत्यत्र न भवति भक्तं नाम अन्नम् अग्निष्टोमे प्राक्तनपङ्क्तिं पश्यन्तु अग्निष्टोमे दीयते भक्तम् आग्निष्टोमिकम् अस्तु नाम वस्तुतस्तु इत्यतः यदा आरब्धं वर्तते तत् अग्रे कथयति कार्यग्रहणात् अग्निष्टोमे दीयते हिरण्यम् इत्यत्र न भवति नाम कार्यग्रहणस्य कृतं वर्तते अतः अग्निष्टोमे यद् हिरण्यं दीयते तत्र भववत् प्रत्ययो न भवति इति अग्रे कथयति न हि अग्निष्टोमे हिरण्यं क्रियते इति भाष्ये स्पष्टम् अग्निष्टोमे हिरण्यं न क्रियते इति भाष्ये स्पष्टं वर्तते परन्तु अत्र वस्तुतः इत्यतः आरभ्य यः विशेषः उक्तः बालमनोरमाकारेण सः विशेषः किं भाष्यसम्मतः अस्ति वा इत्यत्र भाष्यमपि सकृत् द्रष्टव्यं अयं किं कथयति तत् पश्यामः तत्त्वबोधिनिकारः प्रावृषेण्यमिति प्रावृषेण्यः इति भवार्थे विहितः सः इहापि अतिदिश्यति भावः शारदमिति सन्धिवेलाद्युनक्षत्रेभ्योऽण् एवं तर्हि अनेन बालमनोरमाकारेण यदुक्तं तद्भाष्ये अस्ति वा इति द्रष्टव्यम् अथवा शेखरादिषु प्रतिपादितं वा इति वा द्रष्टव्यं समीचीनम् एतावत् प्रतिपाद्य ततः कथयति मूले इति तद्धितेषु प्राग्वतीये ठञधिकारे कालात् इत्यधिकारः सम्पूर्णः नाम कालाधिकारः अत्र सम्पन्नो भवति व्याख्याता अपि कथयति इति तद्धितेषु प्राग्वतीये ठञधिकारे कालात् इत्यधिकारः नाम ठञधिकारे यः कालाधिकारः वर्तते सः कालाधिकारः सम्पन्नः समीचीनम् एवञ्च इदं प्रकरणमपि अत्र समाप्तं भवति अस्य प्रकरणस्य अन्तिमः चतुर्थः पाठः चापि अत्र समाप्तः भवति अग्रिमे प्रकरणे वयं ठञ्विधिप्रकरणम् अग्रिमे पाठे ठञ्विधिप्रकरणम् आदाय वयम् अत्र उपस्थिताः भविष्यामः अत्रैव मङ्गलं क्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते नमः सर्वेभ्यः श्रोतृभ्यः।